ततो विमानादजविष्णुरुद्रा स्त्वद्गोपुरद्वार्यवरुह्य सद्यः स्त्रियः कृता देवि तवेच्छयैव सविस्मयास्त्वन्निकटं समीयुः कृतप्रणामास्तव पादयुग्म नखेषु विश्वं प्रतिबिम्बितं ते विलोक्य साश्चर्यममोघवाग्भिः पृथक् पृथक् तुष्टुरम्बिके त्वाम् नुतिप्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाय रक्षार्थशक्तिं हरये महालक्ष्म्याख्यां च लीलानिरते ददाथ गौरीं महाकाल्यभिधां च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ती बद्धाञ्चलीं स्तान् स्मितपूर्वमात्थ ब्रह्मन् हरे रुद्र मदीयशक्ती त्रयेण दत्तेन सुखं भवन्तः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्तु मे शासनया विनीताः मान्या भवद्भिः खलु शक्तयो मे स्यात् शक्तिहीनं सकलं विनित्यं स्मरेत मां सन्ततमेव मुक्त्वा प्रस्थापयामासिथ तां स्त्रिमूर्तीन् नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वं गता आरुरुहुर्विमानं सद्यस्तिरोधाः ससुधा समुद्रो द्वीपो विमानश्च तिरो बभूवुः एकार्णवे पङ्कजसन्निधौ च हतासुरे ते खलु तस्थिवांसः दृष्टं नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति च न व्यजानन् ततस्त्रयस्ते खलु सत्यलोक वैकुण्ठकैलासकृताधिवासाः ब्रह्माण्डसृष्ट्यादिषु दत्तचित्ता स्त्वां सर्वशक्ताम भजन्त देवी सुधासमुद्रं तरलोर्मिमालं स्थानं मणिद्वीप मनोपमं ते मञ्चे निषण्णां भवतीं च चित्ते पश्यामि ते देवि नमः प्रसीद।